वेकमण गोविंद गोविंद श्री देवी की जय श्रीमा वेकनाथार्य कविताकिसरी वेदांताचार्य वर्यो मे सन्निधत्ता सदा हृदि मानातीतप्रथितविभवा मङ्गलं मङ्गलानां वक्षःपीठी मधुविजयिनो भूषयन्ती स्वकान्त्या प्रत्यक्षानु सविकमहिमा प्रार्थिनीनां प्रजानाम् श्रेयोमूर्तिं श्रियमशरणः त्वां शरण्यां प्रपद्ये आविर्भावः कलशजलधावध्वरे वापि यस्याः स्थानं यस्या सरसिजवनं विष्णुवक्षस्थलं वा भूमायस्य भुवनमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञै अनवधिगुणा स्तूयसे सा कथं त्वम् स्तोतव्यत्वं दिशति भवती देहिभिः मेव त्वाम् अनितरगतिः स्तोतुमासं समानः सिद्धारम्भः सकलभुवना श्लाघनीयो भवेयम् सेवापेक्षा तव चरणयो श्रेयसे कस्य न स्यात् यत्सङ्कल्पात् भवति कमले यत्र देहिन्यमीषां जन्मस्तेमप्रलयरचना जङ्गमाजङ्गमानाम् तत्कल्याणं किमपि यमिनाम् एकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवति पादलाक्षा रसाङ्कम् निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायम् विष्णुस्त्वं चेत्यनवधिगुणम् द्वन्द्वमन्योन्यलक्ष्यम् शेषचित्तं विमलमनसां मौळयश्च श्रुतीनाम् सम्पद्यन्ते विहरणविधौ यस्य सय्या विशेषा जननिभजितो जननि भजितोरुज्झितोपाधिगन्धम् प्रत्यग्रूपे हविषि युवयोर् एकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणः नावच्छेदं भजति महिमा नर्तयन् मानसं नः पश्यन्तीषुश्रुतिषु परितः सूरिवृन्देन सार्धम् मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ ब्रह्मे सद्य ददति युवयोर् अक्षसारप्रचारम् अशेष त्वमसि जगतः संश्रयन्ति मुकुन्दं लक्ष्मीपद्मा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान् एवमावर्तयन्तः नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे त्वामे कतिजितपरे यत्प्रियं लोकनाथं किञ्चैरन्तःकलिहमलनैः किञ्चुदित्तीर्णमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दैवतं दम्पतिनः आपन्नातिप्रसवनविधौ बद्धदीक्षस्य विष्णो आचक्युस्त्वां प्रियसहचरीम् ऐकमत्योपपन्नाम् प्रादुर्भावैरपि समतनुः प्राद्वमन्वीयसे त्वं मधुरता दुग्धरासिस्तरङ्गैः धत्ते शोभां हरिमरकते तावकी मूर्तिराद्य तन्वीतुङ्गस्तनभरनता तप्तजाम्बूनदाभा यस्यां गच्छन् तुदयविलयैर्नित्यमानन्दसिन्धौ इच्छा वे गोलसीतलहरी विभ्रमव्यक्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद् विभूतिः यद्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा यस्यां नित्यं नयनशतकै एकलक्ष्यो महेन्द्रः पद्मे तासां प्रणयतिरसौ भावले सैस्त्वदीयैः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्न्नाम् अम्भोरासे अधिगतसुधा संप्लवादुत्थितां त्वां पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लुप्तारम्भा कनकलसै अव्यषिञ्चन् गजेन्द्राः आलोक त्वाम् अमृतसहजे विष्णुवक्षस्थलस्ताम् सा शरणमगमन् सावरोधा सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितां त्वत्कटाक्षैः सर्वाकारा स्थिरसमुदयाम् सम्पदं निर्विसन्ति आर्तत्राणा पृथिवीरमृता सारनीलाम्बुवाहैः अम्भोजानां उषसि मिषताम् अन्तरङ्गैरपाङ्गैः यस्यां यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्या अहमहमिका तन्वते सम्पदोघ गा, योगारम्भत्वरितमनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिहये धारयन्ते धनायाम् तेषां भूमे धनपतिगृहादम्बरादम्बुधेर्वा दारा निर्यान्त्यधिकमधिकं वाचितानां वसूना श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीरं तव पदयुगं चेत क्षत्रच्छाया सुभगशिरसस्तामरस्मेरपा श्लाघाशब्दा श्रवणमुदिता स्रग्मिणः सञ्चरन्ती ऊरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते आताकाङ्क्षा जननि युवयोर् एकसेवाधिकारे मायालीढम् विभवमखिलम् मन्यमानास्तृणाया प्रीत्यै विष्णोस्तव च कृति प्रीतिमन्तो भवन्ते वेलाभङ्गप्रशमनफलम् वैदिकं धर्मसेतुं सेवे से देवीति दे दशमहिला मौलिमालार्चितन्ते क्षेत्रं समितविपदाम् साम्पदाम् पादपद्मम् यस्मिन् ईशन् अमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सा सप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरे लब्धसब्रह्मचर्यैः घर्मे दापत्रय विरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैर् आर्द्रयेधा कटाक्षैः सम्पद्यन्ते भवभयतमे भानवस्त्वत्प्रसादात् भावा सर्वे भगवति हरो भक्तिमुद्वेलयन्तः या ते किन्त्वा अहमायत भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् माता देवी त्वमसि भगवान् वासुदेव पिता मे जातः सोऽहं जननि दयायाः दयाः दत्तो परिजनतया देशिकैरप्यतस्त्वं किं ते भूय प्रियमिति किल स्मेरवक्त्रा विभासि कल्याणानामविकलनिधि कापि कारुण्यसीमा नित्या मोदा निगमवचसा मौळिमन्दारमाला सम्पद्दिव्या मधुविजयिना सन्निधत्तां सदा मे सैषा देवी सकलभुवना प्रार्थना कामधेनुः उपचितगुरुभक्तैरु वेङ्कटेसात् कल्प्यमाना कल्प्यमानां प्रजानाम् सरसिजनिलयायः स्तोत्रमेतत्पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय गुरवे नमः श्रीस्तुति समाप्तम्